ప్రపంచ
Thank you.
ولكنك تجد انك
Shanti, Om Tat Chakra.
स्वस्तिरस्मनः स्वस्तिर्मानुषेभ्यः पौर्णम् जगद्भे शचम् शन्नो अस्तु द्विपदे शम् चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशेषाक्षसहस्रवाद्यशाङ्गणम् पुरुषेण सर्वम् यत्सभव्यम् उदान्तशेषाः यदन्येन निरोहति एतावानस्य महिमा अदवचायापुरुषः पादोऽस्सविश्वाभूतानि पितादस्यापदम् दिवे त्रिपादोऽद्वौ दैपुरुषः पादोऽस्य भवात्मनः पदो विश्वम् व्यक्रामत् सहस्रादर्शने अभि अस्मात् विराजोऽधिपुरुषः स्वजातोऽत्यविश्रतः यत्पुरुषेण हविषा देवायज्ञमदन्वद वसन्तोऽस्याशीलाज्यम् ग्रीष्म यत्र शरद्धविः सप्ता सम्प्रदम् पृषदाज्यम् अशोकस्य क्रेवायज्ञान आरण्यान् ग्राम्याश्रय तस्मात् सर्वगतः सामान्यजज्ञने छन्दांसिजज्ञने तस्मात् एतस्तस्मादजायत तस्मादश्वादजायन्त एतेषो भयादतः गावो हजज्ञे तस्मात् तस्मायः यत्पुरुषम् व्यदतो कतिनाव्यकल्पयन् मुखाव्यवस्य बाहो उच्चयते ब्राह्मणस्य मुखमासीत् बाहोराजन्यः कुतः गौरोतरः स यत्कैश्यः चक्षोऽजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासेदन्तरिक्षम् ज्येष्ठाद्या समवर्तत अर्थाम्भोत्रात् तथा लोकाकल्पयन् वेदाहमेकम् पुरुषम् तस्य त्वष्टाविदत्कल्पमेति तत्पुरुषस्य विश्वमाचारमचेदाहमेकम् पुरुषम् महान्तम् आदित्यवर्णतमसः परस्तात् त्वमेव विद्वानहृदय भवति नान्यः पन्था विद्यतेयनाय प्रजापतिश्च विकल्पे अजायमाना बहुधा विजायते तस्य धीराः परिजायन्ते यौनिम् अवलीचीनाम् पदमिच्छन्ति वेदसः यो देवे कादवति यो देवानाम् प्रणीमहे गातुम् यज्ञाय गातुम् यज्ञवदे दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः भूर्गञ्जगादेशतम् शन्नोऽस्तु त्रिपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् विन्देयम् तामस्वम् पुरुषाणम् अश्वपूर्वान् रथमध्यम् हस्तिनाथ प्रमोदिनी श्रियम् देवी उपप्रिये श्रीमादेवी दृषताम् काम् सोऽस्मिताम् हिरण्यप्राकाराणान्ताम् ज्वलन्तीम् चित्ताम् तर्पयन्ति पद्मे स्थिताम् पद्मवर्णान्तामिलोकत्वये श्रियम् चन्द्राम् प्रभासाम् दृष्टाप्रवन्ते श्रियम् लोके देवचिष्टावताराम् ताम् पद्मिनीयेन शरणमहम् प्रपद्ये लक्ष्मीर्णे कस्यताम् त्वाम् प्रणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तमक्षोदबिल्वः तस्य पदानि तपसानुगन्तुमाय
Namaste, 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 Nama